श्रीकाञ्चीकामुकोटिपीठाधीश्वर जगद्गुरु श्रीमच्चन्द्रशेखरेन्द्रसरस्वती महास्वामी श्रीचरणारविन्द अष्टोत्तरशतनामावली ॐ श्रीचन्द्रशेखरेन्द्र अस्मद् आचार्याय नमो नमः ओम श्री ंद्रमौलीज मधुपाए नमो ओम आचार्यपाद अधिष्ठान अभिषिक्ताय नमो नम भगवत स्वरूपाय नमो नम ओं गरिष्ठाय नमो नमः ॐ नकादिमहायोगिसदृशाय नमो नमः ॐ महादेवेन्द्रहस्ताब्जसञ्जाताय नमो नमः ॐ महायोगिविनिर्भेद्यमहत्त्वाय नमो नमः ॐ कामकोटिमहापीठाधीश्वराय नमो नमः ॐ कलिदोषनिवृत्तेककारणाय नमो नमः ॐ श्री श्रीशङ्करपदाम्भोजचिन्तनाय नमो नमः ॐ भारती कृत भारतीकृतजिह्वाघ्रनर्तनाय नमो नमः ॐ ओम् कटाक्षाय नमो नमः ॐ ओम् कान्तिनिर्जितसूर्येन्दुक्रमाभाय नमो नमः ॐ ओम् अमन्दानन्दकृन्मन्दगमनाय नमो नमः ओम् अद्वैतानन्दभरिताय च नमो नमः ॐ कटीतटालसच्चारुकाषायाय नमो नमः ॐ कटाक्षमात्रमोक्षेच्छाजनकाय नमो नमः ॐ बाहूदण्डालसद्वेन दण्डकाय नमो नमः ॐ फालफागलसद्भूतिपुण्डकाय नमो नमः ओम् नरहासस्फुरद्दिव्यमुखाब्जाय नमो नमः ॐ सुधा मधुरिमामञ्जुभाषणाय नमो नमः ओम् तपनीयतिरस्कारिशरीराय नमो नमः ॐ तपः प्रभा ओम् तपःप्रभासदाराजस्सुनेत्राय नमो नमः ओम् सङ्गीतानन्दसन्दोगसर्वस्याय नमो नमः ओं निर्मग्न तारकाय नमो ओम ओं हस्तकोलासिद्राक्षमकुटा नमो साक्षात् परशिवा साक्षात्शिवा दर्शनाय नमो नमः ओम चक्षुर्गत महापेज्योत्युज्वलाय नमो कृत जगन्मात्र स्वरूपाय नमो नमः ओम् क्वचिद्बालजनात्यन्तसुलभाय नमो नमः ॐ क्वचिन्महाजनातीव दुष्प्रापाय नमो नमः ॐ गोब्राह्मणहितासक्तमानसाय नमो नमः ॐ गुरुमण्डलसम्भाव्यविदेहाय नमो नमः ॐ भावनामात्रसन्तुष्टहृदयाय नमो नमः ्या्या्य भाव्या दिव्यश्रीपदाबा नमो नम ओं व्यक्ता व्यक्तराने कचित्कलाय नमो नम ओं रक्तशुक्ल प्रभाश्र पादुकाय नमो नम ॐ ओम् भवनाय नमो नमः ॐ ओम् भास्कराय नमो नमः ॐ भक्तकामलताकल्पपादपाय नमो नमः ॐ भक्तिमुक्तिप्रदानेकशक्तिनाय नमो नमः ॐ शरणागतदीनार्तरक्षकाय नमो नमः ॐ शमादिषट्कसम्पत्प्रदायकाय नमो नमः ॐ सर्वदा सर्वथा लोकसौख्यदाय नमो नमः ॐ सदा नव नवनवाकाङ्क्ष्यदर्शनाय नमो नमः ओम् सर्वहृत्पद्मसञ्चारनिपुणाय नमो नमः ओम् भक्तकामलताकल्पपादपाय नमो नमः ॐ स्वप्नदर्शनभक्थेष्टसिद्धिदाय नमो नमः ॐ सर्ववस्तुविभाव्यात्मसद्रूपाय नमो नमः ॐ दीनभक्तावनेकान्तदीक्षिताय नमो नमः ॐ ज्ञानयोगबलैश्वर्यमाणिताय नमो नमः ओम भाव माधुर्य कलिता भयदाय नमो नमः ओम सर्व सौहार्दाय नमो नमः ओम मूकी भूतने नमो नमः ओम शीतली कृत सेवकाय नमो नमः ओम भोग मोक्ष नमो नमः ओम शीघ्र सिद्धि नमो नमः ముఖ్యార్థ ఓమమానీముఖ్యాతసిద్ధిదాయ నమో నమైకరంద ప్రబోధాయ నమో నమ నిత్యా నిత్య వివేక ప్రదాయకాయ నమో నమ ఓం ప్రత్యగేకర సాఖండ ప్రత్యేకరసాఖచుత్సకాయ నమో వైరాగ్య సిద్ధిదాయ నమో నమ ओम् नमो नमः क्षेत्रक्षेत्रज्ञप्रत्येकदृष्टिदाय नमो नमः ओम् क्षयवृद्धिविहीनात्मसौख्यदाय नमो नमः ओम् तूलाज्ञानविहीनात्मतृप्तिदाय नमो नमः ओम् मूलाज्ञानबाधितात्ममुक्तिदाय नमो नमः ओम् भ्रान्तिमेघोच्छाटनप्रभञ्जनाय नमो नमः ॐ शान्तिवृष्टिप्रदा मोघजलदाय नभो नमः ॐ एककालकृतानेकदर्शनाय का नमो नमः ओम् एकान्तभक्तसंवेद्यस्वगताय नमो नमः ओम् श्रीचक्ररथनिर्माणसुप्रथाय नमो नमः ॐ ओम् श्रीकल्याणदरामेयश्लोकाय नमो नमः ओम् आश्रिताश्रयणीयत्वप्रापकाय नमो नमः ॐ अखिलान्देश्वरी कर्णभूषकाय नमो नमः ॐ गणयात्रा सशिष्यगणयात्राविधायकाय नमो नमः ॐ ओम् साधुसङ्गनुतामेयचरणाय नमो नमः ओम् अभिन्नात्मैक्यविज्ञानप्रबोधकाय नमो नमः ओम् भिन्नभिन्नमतैश्चाभिपूजिताय नमो नमः ॐ तत्तद्विपाकसद्बोधब्दायकाय नमो नमः ओम तत् भाषा प्रकटित स्वहीदाय नमो नमः ओम तत्र तत्र कृतानेक सत्कार्याय नमो नमः ओम चित्र चित्र प्रभाव प्रसिद्धिकाय नमो नमः ओम लोकानुग्रह कृतकर्मनिष्ठिताय नमो नमः ओम लोकोद्धति महद् दूरी नियमाय नमो नमः ओम सर्व वेदांत सिद्धांत सम्मताय नमो नमः ओम् कर्मब्रह्मात्मकरणमर्मज्ञाय नमो नमः ॐ सदाचार रक्षकाय नमो नमः ओम् धर्मार्तकाममोक्षप्रदायकाय नमो नमः ओम् पदवाक्यप्रमाणादिपारीणाय नमो नमः ओम् पादमूलनतानेकपण्डिताय नमो नमः ॐ वेदशास्त्रार्थसद्गोष्ठीविलासाय नमो नमः ॐ वेदशास्त्रपुराणादिविचाराय नमो नमः ॐ वेदवेदाङ्गतत्त्वप्रबोधकाय नमो नमः ॐ वेदमार्गप्रमाणप्रख्यापकाय नमो नमः ॐ निर्निध्रतेजोविजित निद्राढ्याय नमो नमः ओम् निरन्तरमहानन्दसम्पूर्णाय नमो नमः ॐ स्वभावमधुरोदारगाम्भीर्याय नमो नमः ॐ सगजानन्दसम्पूर्णसागराय नमो नमः ॐ नादबिन्दुकलातीतवैभवाय नमो नमः ॐ वादभेदहीनात्मबोधदाय नमो नमः ॐ द्वादशान्तमहापीठनिषण्णाय नमो नमः ओम् देशकालापरिच्छिन्नदृग्रूपाय नमो नमः ॐ निर्माणशान्तिमहितनिश्चलाय नमो नमः ॐ निर्लक्ष्यलक्ष्यसंलक्ष्य नमो नमः ॐ श्रीषोडशान्तकमलसुस्थिताय नमो नमः ॐ श्री, श्री सरस्वत्यै नमो नमः इति श्रीकाञ्चीकामुकोटिपीठाधीश्वर जगद्गुरु श्री महास्वामी श्री चरणारविन्द अष्टोत्तरशतनामावली समाप्ता ॐ शान्तः शान्तः शान्तिः हरिः ॐ